सहस्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु सुबीजाभानो विदधे भुजगमयः अग्निजुहामनवः सूरचक्षुषो विश्वेनो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येम जगज्जनतराः स्थिरैरन्वयस्वस्वभागंसस्तानो दिव्यसेमहीने महिता जरायोः सतमिन्नो शरदो अन्तिदेवा जगन्नानश्चकराजरसन्धनो नाम उदरासो जतरपीतरो भवन्ति मानो मध्यादेवविषदायुवन्तोः आदित्यौरदितिरन्तरिक्षमादिजन्माता सविता सपुत्रः विश्वे देवा हरितिः पञ्चजना हरित्यजातमदित्यजानित्वम् योः शान्तिरन्तरिक्षमो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः